आतंकवादं विरुद्ध भारतस्य पाकिस्तानाय मुखभञ्जनं करं प्रत्युत्तर लोकसभाध्यक्षः ओम बिरलाः संसद अध्यक्षाणां पञ्चमे विश्व सम्मेलने पाकिस्तानं आतंकवादस्य निर्यात देशत्वेन प्रत्यपादयत। अन्ताराष्ट्रिय समुदायः आतंकवादस्य निर्यात देशं पाकिस्तानं अपाकर्तुं अभियाचत। पाक प्रतिनिधि भूताय प्रत्युत्तरत विरलाः आतंकवादिनां विरुद्ध कार्यचरणम्। बिहारे जलौघ स्थिति गभीरतां भजते। षोड जनपदानां एकाशीति लक्षाधिकाः जनाः सन्ति दुष्प्रभाविताः। ऋतुविज्ञान विभागेन पश्चिम बंगाल ओडिशा चेति राज्ययोः नैकेषु भागेषु अतिवृष्टिः संचेतिता। एषमः विंशति विंशति वर्षीयं स्वच्छता सर्वेक्षण परिणामः समुद्घोषितः। वार्षिक स्वच्छता सर्वेक्षणस्य पञ्चमे संस्करणे अपि इंदौर नगरम् अग्रत्वम् अभजत। गुजरात राज्यस्य सूरत नगरम् द्वितीयम्, महाराष्ट्रस्य नवी मुंबई च तृतीये स्थानम् भजते। प्रधानमन्त्रिणा नरेन्द्र मोदिना वर्धापनानि वितरानि, प्रोक्तं च यत् अनया प्रतिस्पर्धात्मक भावनया स्वच्छ भारत अभियानं सबलीभविष्यति। चीन देशेन साकं सीम्नि गतिरोधम् अपाकर्तुं प्रक्रिया वर्धयिष्यते इति प्रोक्तं भारतेन। विदेश मन्त्रालयेन स्पष्टीकृतं भारत चीन सीम प्रकरणेषु परामर्श समन्वय कार्यकारी तन्त्रोपवेशनम् अचारितम्। वर्तमान पद्धत्या समस्या समाधातुं समपतिः प्रकटिता। कोरोना विरुद्धं भारतीय संघर्षो स्वास्थ्य लाभ प्राप्तवतां मानांकाः अनवरतं विवर्धते तरां। स्वास्थ्य लाभे चतुःसप्ततिमितः परिष्कारः देशे एकस्मिन्नेव देशे नवलक्षाधिकानि परीक्षाणि जातानि। वैश्विक कोरोना प्रकरणानि सपाद द्विकोट्यप्यधिकानि, प्रायः अष्टलक्ष संख्याकाः जनाः कालग्रासी भूताः। अभिवादये अहमस्मि अनीता, अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। देशस्य नैकेषु राज्येषु जलौघस्थितिः वर्तते गभीरा। जलौघकारणेन अशेषे हि देशे जनजीवनं वर्तते दुष्प्रभावितं। नैकेषां नदीनां जलस्तरं संकटचिह्नतोप्यधिकमवर्धत। जलौघकारणेन सर्वाधिकं दुष्प्रभावितं वर्तते बिहार राज्यम्। राज्यस्य षोडश जनपदानां एकाशीति लक्ष संख्याकाः जनाः जनजीवनम् अस्तव्यस्तायितम्। नैकत्र नदीस्तरं संकटचिह्नम् अतिक्रामते। अपरत्र कुत्रचित् नदीनां जलस्तरे न्यूनता कारणेन संकटं किञ्चित् न्यूनायते इति। साहाय्योद्धारं कार्याणि सजवं विधीयन्ते। प्रायः सार्धचतुःशतं सामुदायिक पाकशालासु पञ्चदशसहस्राधिक त्रिलक्ष संख्याकाः जनाः भोजनं प्राप्नुवन्ति। साम्प्रतं यावत् षड्विंशतिसहस्राधिक नवलक्ष जनेभ्यः साहाय्यराशिः उपकल्पितः। राष्ट्रीय राजधानी क्षेत्रे अपि गत द्विदिनारभ्य वृष्टिः जाजायत। वृष्टिकारणेन एकतः चर्मः न्यूनायते, अपरतः सर्वत्र जलापूरस्थितिः वर्तते। मार्गेषु नैकत्र जलपूरकारणेन समस्याः समभिवर्धिताः। मार्गेषु यानानां सम्मर्दः दरीदृश्यते। दिल्लीम् अतिरिच्य नोएडा, गाजियाबाद, फरीदाबाद, गुरुग्राम चेति नगरेषु अपि स्थितिः तादृशी एव वर्तते। मार्गेषु जलपूरस्थितिकारणेन यातायातः गभीरतया दुष्प्रभावितः। गुरुग्राम आरक्षिबलेन जनाः प्रार्थ्यन्ते यत् आवश्यकतायां सत्यामेव गृहाद् निगमनं करणीयं, नो चेत् गृहे एव संतिष्ठेयुः। उत्तर प्रदेशे अपि महानद्यः संकटचिह्नम् अतिक्राम्य प्रवहन्ते, येन हि षोडश जनपदानां नैके ग्रामाः जलमग्नाः जाताः। मुख्यमन्त्रिणा योगी आदित्यनाथेन जलौघ प्रभावित जनपदेषु स्थितिं सूक्ष्मतया अवलोकयितुं जनपदाधिकारिणो निर्दिष्टाः सन्ति। अम्बेडकर नगरम्, अयोध्या, आजमगढ़, बहराइच, बलिया, बाराबंकी, बस्ती, बदायूं, देवरिया, गोंडा, गोरखपुर, लक्ष्मीपुर, खीरी, कुशीनगर, संत कबीर नगर, शाहजहांपुर, सीतापुर चेति जनपदेषु नैके ग्रामाः सन्ति दुष्प्रभाविताः। बंगाल खात्यां कतिपय दिवसेभ्यः अपीड कारणेन गत चतुर्विंशति होरावधौ ओडिशायाः सर्वेषु जनपदेषु वृष्टिः जाजायते। उत्तरी दिग्भागेषु वर्तीय क्षेत्रेषु च प्रायः दश जनेभ्यः आगामिष अष्टचत्वारिंशत् होरावधौ अतिवृष्टेः संचेतना प्रख्यापिता अस्ति। महाराष्ट्र राज्यस्य नैकेषु भागेषु गत कतिपय दिवसेभ्यो बृहन्मात्रायाम् अतिवृष्टिकारणेन
जलबंधेषु जलाशयेषु च जलस्तरं विवर्धितं। सतारायां अतिवृष्टिकारणेन स्थानीय प्रशासनेन विभिन्न जलबंधेभ्यो जलं प्रवाहितम्। अचिमैव क्रिकेट क्रीडातो सन्यस्ताय भारतीय क्रिकेट दलस्य पूर्वं दलनायकाय महेंद्र सिंह धोनी वर्याय प्रधानमन्त्रिणा नरेंद्र मोदिना हृदयस्पर्शी पत्रमेकं व्यलेखि। श्री मोदी अवोचत् यत् भवति नवभारतस्य आत्मा दृश्यते। मैं पल दो पल का शायर हूँ, पल दो पल मेरी कहानी है, पल दो पल मेरी हस्ती है, पल दो पल मेरी जवानी है। अगस्त मासस्य पञ्चदशे दिनांके भवता एकं दृश्य श्रव्य संदेशं प्रख्याप्य अशेष राष्ट्रस्य ध्यानम् आकर्षितम्। त्रिंशत्यधिकैकशतकोट्यधिकाः जनाः यद्यपि अनेन निर्णयेन निराशतां गताः, तथापि क्रिकेट जगति भारताय भवदीय योगदानाय सर्वे कृतज्ञतां संधारयन्ति। क्रिकेट मानांकाः भवदीय भव्य क्रिकेट जीवनं प्रमाणयन्ति। दलनायक रूपेण भारतं अग्रे सारयितुं त्वदीयं योगदानं वर्तते भव्यतरम्। क्रिकेट इतिहास क्रमे भवत्नाम देदीप्यमान दलनायकत्वेन क्रिकेट क्रीडकत्वेन विश्वस्य भव्यतम प्रभावशाली क्रीडकत्वेन सर्वदैव स्मृतिपथे आयास्यति। काठिन्यकाले दलं भवदुपरि अवर्तत समाश्रितं। भवदीय समापनक्रमः विशेषतया अस्य शताब्दस्य एकादशे वर्षे क्रीड्यमाने विश्वचषकस्पर्धायां भवदीया क्रीडा आगामी संततिः अनवरतं स्मरिष्यति। किन्तु महेंद्र सिंह धोनी केवलं मानांकं यावत् नैवास्ति स्थिरम्, अपितु भवान् क्रिकेट आकाशे देदीप्यमान क्रीडकत्वेन सर्वदा स्मरिष्यते। विनम्र पृष्ठभूमिधारको भवान् एकस्मिन् सामान्य कुटुंबे लब्धजन्मश्च राष्ट्रियस्तरे स्वीयं कौशलं प्रादर्शयत्, राष्ट्रियाभिमानं सगर्वं उदतोलयत्। भवदीयम् इदं साफल्यम् आगामि संतत्यै प्रेरणास्पदं सेत्स्यति ये सामान्य कुटुंबिनो वर्तन्ते। भवान् अभिनव भारतीय भावनायाः प्रातिनिधित्वं विदधाति, यत्र हि न खलु कुटुंबः भविष्यं निर्माति। नैकस्यां स्थित्यां भवान् दलस्य उत्साहं समभिवर्धयत्। अस्य शताब्दस्य सप्तमे वर्षे एकादशे च वर्षे क्रीड्यमान विश्वचषकस्पर्धा अस्य उत्कृष्टोद्धारणं विद्यते। सैन्यबलीयं भवत्स्नेहं वर्तते अतीव आह्लादकम्। भावी जीवनाय भवते कोटिशः शुभकामनाः। मुझसे पहले कितने शायर आए और आकर चले गए, कुछ आहें भर कर लौट गए, कुछ नगमे गा कर चले गए। प्रधानमन्त्रिणो नरेन्द्र मोदिनः पत्रं प्रत्युत्तरता धोनी महेन्द्र सिंहः प्रधानमन्त्रिणे मोदिने धन्यवादं व्यतनोत्। महेन्द्र सिंह धोनी ट्वीट माध्यमेन अवोचत् यत् एकः कलाकारः सैनिकः क्रीडकश्च प्रशंसां कामयति। ते इच्छन्ति यत् तृतीय परिश्रमः बलिदानं सर्वे जानीयुः। प्रधानमन्त्री नरेन्द्र मोदी महोदय, भवत्पक्षतः प्राप्त प्रशंसायै शुभकामनायै च धन्यवादं विज्ञापयामि। केन्द्रीय नगरवास कार्यमन्त्री हरदीपः सिंहपुरी एषमः विंशति विंशति वर्षीयं स्वच्छता सर्वेक्षण परिणामान् उद्घोषयत्। वार्षिक स्वच्छता सर्वेक्षणस्य पञ्चमे संस्करणे पुनरेकवारं इन्दौर नगरम् अग्रत्व अभजत। गुजरात राज्यस्य सूरत नगरं द्वितीयं, महाराष्ट्रस्य नवी मुंबई च तृतीयं स्थानं भजते। शतं नगर निकाय राज्य श्रेण्यां छत्तीसगढ़ प्रथमं स्थानं समधिगतवत्। गंगां निकटवर्ती नगरीयेषु वाराणसी राष्ट्रस्य सर्वोच्च स्वच्छ सैन्य शिविरत्वेन जालंधरम् अग्रत्वं भजते। चत्वारिंशल्लक्षाधिक नगरीयं श्रेण्याम् अहमदाबाद नगरं दशतो चत्वारिंशत् लक्ष संख्यायां विजयवाड़ा त्रिलक्षतो दशलक्ष संख्याकेषु मैसूर नगरं दिल्ली नगरं च स्वच्छ राजधानी क्षेत्रत्वेन विजितवत्।
प्रधानमंत्री नरेंद्र मोदी स्वच्छ सर्वेक्षण सर्वोच्च स्थान करणार्थम तेन ट्वीट माध्यमेन उक्तम यत् स्वच्छ सर्वेक्षणे विंशति विंशति अधिक सर्वोच्च स्थाने बहु अधिकं स्थानं प्राप्तवन्तः ते शुभकामनाः अपि दत्तवन्तः स्वच्छता सुनिश्चित करणार्थं स्वप्रयासैः तेन प्रोदीरितम् एतत् शुभाशसाः प्रतिस्पर्धात्मक भावनया स्वच्छ भारत मिशने अपि बलं प्राप्यते। चीन देशेन साकं सीम्नि गतिरोधम् अपाकर्तुं प्रक्रिया वर्धिष्यते इति प्रोक्तं भारतेन। विदेश मंत्रालयेन स्पष्टीकृतं भारत चीन सीमा प्रकरणेषु परामर्श समन्वय कार्यकारी तंत्रस्य 18 उपवेशने आचरितं वर्तमान पद्धत्या समस्या समाधातुं सहमतिः प्रकटिता। कोरोना विरुद्धं भारतीय संघर्षो स्वास्थ्यलाभ प्राप्तवतां मानांकः अनवरतं विवर्धिततरां स्वास्थ्यलाभे 74 परिष्कारः देशे एकस्मिन्नेव दिने 9,00,000+ परीक्षणानि जातानि। वैश्विक कोरोना प्रकरणानि सपाद 2,00,000+ प्रायः 8,00,000 संख्याकाः जनाः कालग्रासीभूताः। वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् मंगलम्। इस घर में अंडे देने से हमें कोई नहीं रोक सकता। मैं रोक सकता।